नमामि श्री वेंकटेशं सर्वानिष्टनिवारकं सर्वाभीष्टप्रदं श्रीशं रामार्याभीष्टदैवतम् यत्कृपा कारुण्यबलात् श्रीमध्वशास्त्रं भाति मया अस्तु एषा भक्तियुक्ता रामाचार्यगुरुपादयोः सेवा। नमो भगवते तस्मै सर्वतः परमायते सर्वप्राणिहृदिस्थाय वामनाय नमो नमः। पूर्वतन उपन्यासे मुमुक्षुणा वैराग्यं किं सम्पादनीयं तथा मुक्तनियामक भगवत्स्वरूपस्य विषये नचिकेतसा याचितज्ञानं तत् अतिगोप्यत्वात् संक्षेपेण यमदत्त उत्तरप्रकारं ज्ञातवन्तः स्म। अथ द्वितीयाध्यायस्य प्रथमावल्यां चतुर्थः मन्त्रः। अयं मन्त्रः जागृत स्वप्न सुषुप्ति प्रेरकत्वादिना भगवतो माहात्म्यं प्रतिपाद्य तज्ज्ञानेन ज्ञानी मोक्षम् आप्नोति इति विशदयति। अयं मन्त्रः 32 अक्षराण्योपेत अनुष्टुपछन्दोबद्धः। श्रुतिमन्त्रः अस्ति स्वप्नान्तं जागरितान्तं चोभौ येनानुपश्यति महान्तं विभुमात्मानं मत्वा धीरो न शोचति। मुक्तनियामक ब्रह्मस्वरूपं विस्तारेण ब्रूहि इति आकांक्षायां पृष्टो यमः विस्तारेण आह स्वप्नान्तम् इति। स्वप्नान्तं जागरितान्तं चोभौ येनानुपश्यति। स्वप्नान्तं जागरितान्तं च स्वप्नान्तं सुषुप्तिं जागरितान्तं स्वप्नं च उभौ येन अनुपश्यति। उभौ सुषुप्ति स्वप्नौ येन भगवता प्रेरितः जीवः अनुपश्यति पश्यति। महान्तं विभुमात्मानं मत्वा धीरो न शोचति। तं महान्तं परममहत्वोपेतं सर्वोत्तमं वा विभुमात्मानम् अतएव विभुमात्मानं मत्वा ज्ञात्वा धीरः ज्ञानी न शोचति मोक्षं च विन्दति इत्यर्थः। स्वप्नान्तं जागरितान्तं चोभौ येनानुपश्यति महान्तं विभुमात्मानं मत्वा धीरो न शोचति। परमतवादिनः उत्तरत्र वक्ष्यमाण य इदं मध्वदं वेद आत्मानं जीवम् इति सामानाधिकरण्यात् यदेवेह तदमुत्र इत्यादेश्च अस्मिन् अध्याये जीवेश अभेद एव प्रतिपाद्यते इति वदन्ति। तत् असत्। किं नाम हन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनं यथा मरणं प्राप्य आत्मा भवति गौतम इति उत्तरत्र जीवेश भेदस्यैव उक्तत्वेन तत् विरोधात् इति। अतः परमतवादी प्रदर्शित यद्वाक्यस्य अन्यथा प्रतीति निरासाय अत्र तत्
द्वितीयाध्यायस्य द्वितीयावल्यां षष्ठः मन्त्रम् आदौ योज्यम् इति अभिप्रायेण तत् मन्त्रम् अत्र एव भाष्ये व्याख्याति श्रीमदाचार्यः। हन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनं यथा मरणं प्राप्य आत्मा भवति गौतम। अस्य मंत्रस्य अर्थम् एवं विशदयति आचार्यः। इदं गुह्यं ब्रह्म प्रवक्ष्यामि यथा मरणं प्राप्य जीवो भवति तच्च प्रवक्ष्यामि जीवेश्वर भेद ज्ञापनाय इति। स्वप्नान्तञ्च इत्यतः पूर्वं हन्तत इदं प्रवक्ष्यामि इति प्रतिज्ञावाक्यं द्रष्टव्यम् इति भावेन तच्च इति सम्बन्धः। अत्र परमतवादिनः पृच्छेयुः इदं गुह्यं प्रवक्ष्यामि इति प्रतिज्ञा असङ्गता। जीवस्य मरणानन्तरं यद्भवति तच्च वक्ष्यामि इति किमर्थम् अपृष्टार्थ प्रतिज्ञा क्रियते इति। अतः उक्तं जीवेश्वर भेद ज्ञापनाय इति। मुमुक्षोः जीवेश्वर वैलक्षण्य ज्ञानम् आवश्यकम् तज्ज्ञापनाय अपृष्टार्थ प्रतिज्ञा कृता इत्यर्थः। अत्र इयं शंका आयाति यदि अत्र जीवेश्वर ज्ञापनाय प्रतिज्ञा चेत् उत्तरत्र तयोः वैधर्म्य उक्तिः स्यात्। तत् कः अस्ति? अस्ति एव तथा तत् उभयोक्तिः। तथा हि योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः स्थाणुमन्येऽनुसंयन्ति यथा कर्म यथा श्रुतम्। य एष सुप्तेषु जागर्ति कामं कामं पुरुषो निर्ममाणः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते इति जीवेश्वरयोः तथा उक्तत्वात्। अतः तत्वाक्यं भाष्ये व्याचष्टे यः कर्मफलभोक्ता सुप्त्यादिमान् स जीवः। यः प्रलयादिषु जीवेषु सुप्तेषु जागर्ति स विष्णुः परब्रह्म इत्यर्थः। यः कर्मफलभोक्ता इत्यनेन योनिमन्ये इत्यादिकं व्याख्यातम्। सुप्त्यादिमान् इत्यादिपदेन शोकमरणादिपरिग्रहः। य एष सुप्तेषु इत्यस्य व्याख्यानं यः प्रलयादिषु इति। जागर्ति इति अनन्तरं यः शोकराहित्यात् शुक्रं यश्च नित्य अमृतः यश्च सर्वलोकाश्रयो यञ्च कोऽपि नात्येति इति ग्राह्यम्। अत्र परमतवादिनः इदं प्रष्टुं शक्यते जीवः सुप्तिशोकादिमान् विष्णुः तु तेषु सुप्तेषु जागर्ति शोकादिरहितश्च इति अस्तु तयोः भेदः। जीवस्य कर्मफलभोक्तृत्वेन कथं तयोः भेदसिद्धिः? विष्णोः अपि कर्मफलभोक्तृत्व अङ्गीकारात् इति। मैवम् यतः अत्र
कर्मफलं श्रुत्युक्तं जीवस्य योन्यादिगमनमेव विवक्षितम् नहि जीवस्य यत् योन्यादिगमनं तत् ब्रह्म प्राप्नोति अतः तयोः भेदः सिद्धः इति इदमेव भाष्ये स्पष्टीकरोति नहि जीवस्य योन्यादिगमनं ब्रह्म इति अत्र प्राप्नोति इति शेषः यद्यपि जीवनियामकतया योन्यादिगमनमपि प्राप्नोत्येव ब्रह्म तथापि न स्वकर्मार्जित शरीर प्राप्त्यर्थम् अत एव श्रुतौ शरीरत्वाय इत्युक्तम् इति भावः जीवेश्वर भेद ज्ञापनं च किमर्थम् इत्यतः आह जीवात् भेदेन ज्ञातं हि ब्रह्म यथावत् ज्ञातं भवति इति ब्रह्मणो यथावत् ज्ञानं च नचिकेतसा प्रार्थितम् इति भावः अथ द्वितीयाध्यायस्य द्वितीयावल्यां पञ्चमः मन्त्रः अयं मन्त्रः एतत् स्वाप्न जागृदादिप्रवर्तकं जीवस्य हृदि स्थित्वा सुखसारस्यैव भोक्तृः सकल जगत् ईशानं व्याप्तं सर्वोत्तमम् आत्मानं वेद्य ज्ञानी स्वात्मानं रक्षितुं न इच्छति इति प्रतिपादयति अयं मन्त्रः 36 अक्षराण्योपेत बृहती छन्दोबद्धः श्रुतिमन्त्रः अस्ति य इदं मध्वदं वेद आत्मानं जीवमन्तिकात् ईशानं भूतभव्यस्य न ततो विजुगुप्सते एतत् वै तत् य इदं मध्वदं यः अधिकारी एतत् स्वाप्न जागृदादि प्रवर्तकम् इमं मध्वदं मधु सुखम् अस्ति इति तं जीवस्य हृदि स्थित्वा सुखसारभोक्तारम् इति यावत् जीवमन्तिकात् जीवसमीपे तन्नियामकतया स्थितम् आत्मानं भगवन्तं भूतभव्यस्य ईशानं भूतभव्यस्य भूतस्य भव्यस्य वर्तमानस्य च ईशानं प्रेरकं वेद जानाति न ततो विजुगुप्सते सः ततः भगवन्तं नियामकतया ज्ञातत्वात् न विजुगुप्सते गुप रक्षणे स्वस्वरूपम् आत्मानं भोक्तुं रक्षितुं न इच्छते इदं मध्वदं जीवमन्तिकात् आत्मानं भूतभव्यस्य ईशानं वेद न ततो विजुगुप्सते स्वतन्त्र भगवदिच्छया एव मम अपि रक्षा भवेत् अतः अस्वतन्त्रेण मया मम रक्षणार्थं क्रियमाणो यत्नो व्यर्थः इति तत्र उदास्तः इति भावः एतत् वै तत् यत् त्वया पृष्टं तत् एतत् प्राग् उक्तगुणकं वै अत्र वै शब्देन इह जीवनियामकतया जीवहृदि स्थितो भगवान् तस्यैव जीवस्य मुक्तौ सत्यां कथं हृदि स्थितो न भवेत्
तदापि अस्वतंत्रो जीवः स्व इष्टमुक्तेः दातारं स्वतन्त्रं च स्वहृदिस्थं भगवन्तं कथं बहिष्कुर्यात् इति उक्तिप्रसिद्धिं सूचयति। अत्र प्रकारान्तरेण बुद्धिचापल्येन परोदीरितव्याख्यानस्य अवलोकनप्रभावेन यं शंका आयाति स्मृतिपटले। अत्र आत्मानं जीवम् इति सामानाधिकरण्यव्यपदेशेन जीवेश अभेदः प्रतीतेः इति। अतः भाष्ये जीवमन्तिकात् इति श्रुतिपदं व्याचष्टे जीवस्य अन्तिके इति। अनेन जीवम् इति द्वितीया षष्ट्यार्था अन्तिकात् इति पंचमी सप्तम्यर्था इत्युक्तं भवति। अत्र झट् इति संशयम् आयाति। जीवम् इति द्वितीया कुतः षष्ट्यर्थत्वेन व्याख्येया? आत्मानं जीवं स्वान्तिके वेद इति यथाश्रुतार्थे बाधक अभावात् इति। अतः उक्तं न हि स्वस्य स्वयं जीवः अन्तिके भवति इति। स्वयं जीवः स्वस्य अन्तिके हि यस्मात् न भवेत् तस्मात् जीवस्य अन्तिके इति व्याख्येयम् इत्यर्थः। भवद्भिः झट् इति पृच्छेयुः स्वयं जीवः स्वान्तिके कुतो न भवति इति। अतः तस्य भेदसापेक्षत्वात् इति उक्तं वस्त्वन्तरस्य हि दूरत्वम् अन्तिकत्वं वा इति। हि यस्मात् वस्त्वन्तरात् दूरत्वम् अन्तिकत्वं वा न तु तस्यैव तस्मात् एव। अतो जीवः स्वस्यान्तिके न भवति इत्यर्थः। अतः अत्र जीवेश अभेदः न प्रतिपादितः परन्तु हन्तत इदम् इत्यत्र कृत प्रतिज्ञानुसारेण जीवेश भेद प्रति एव अयं मन्त्रः इति स्पष्टम् इति। य इदं मध्वदं वेद आत्मानं जीवमन्तिकात् ईशानं भूतभव्यस्य न ततो विजुगुप्सते एतत् वै तत्। इदानीम् अत्र एव विरमामि। उर्वरितविषयम् अग्रे अनुकरिष्यामः। श्रीकृष्णार्पणम्।